येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् ऋलृक् एवों ऐ औच् अयवरट् लण् ञमङणनं जभै घडधश् जबगडदश् ख फ छ ठ त चटतौ कपै शससर् हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। तृतीयोऽध्यायः चतुर्थः पादः। अधिकरणे बन्धः। अधिकरणे बन्धः अधिकरणे बन्धः संज्ञायां संज्ञायां कर्त्रोर्जीवपुरुषयोः कर्त्रोर्जीवपुरुषयोः न शिवहोः न शिवहोः ऊर्ध्वे शुशिपूरोः ऊर्ध्वे शुशिपूरोः उपमाने कर्मणि च उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायाम् हिंसार्थानां च समानकर्मकाणाम् समासक्तौ सप्तम्यां चोपपीडरुधकर्षः क्षम्यताम् सप्तम्यां चोपपीडरुधकर्षः समासक्तौ प्रमाणे च अपादाने परीप्सायाम् अपादाने परीप्सायाम् द्वितीयायाञ्च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपतिपदि स्कन्दां व्याप्यमान आसेव्यमानयोः अस्य तितृशोः क्रियान्तरे कालेषु नाम्न्यादिशिग्रहोः
नाम्न्यादिशिग्रहोः नाम्न्यादिशिग्रहोः अव्यये प्रेताख्याने अव्यये अयथाभिप्रेताख्याने अव्यये अयथाभिप्रेताख्याने क्रियत्वाणमुलौ क्रियः क्त्वाणमुलौ क्रियः क्त्वाणमुलौ तिर्यञ्चपवर्गे तिर्यच्यपवर्गे तिर्यच्यपवर्गे समीचीनं तिर्यच्यपवर्गे एकनिमिषम् अहं तिर्यञ्चपवर्गे इत्येव अहं कण्ठस्थीकरणं कृतवान् एकवारं पश्यामि एकवारं भवत्याः पुस्तके किम् अस्ति तिर्यच्या इति एव अस्ति महोदय 3 4 60 वा एकनिमिषं तिर्यच्यपवर्गे अस्तु अस्तु समीचीनं तिर्यच्यपवर्गे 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 स्वाङ्गे तस्प्रत्यये कृभ्वोः स्वाङ्गे तस्प्रत्यये कृभ्वोः स्वाङ्गे तस्प्रत्यये कृभ्वोः नाधार्थप्रत्यये च्व्यर्थे नाधार्थप्रत्यये च्व्यर्थे नाधार्थप्रत्यये च्व्यर्थे तूष्णीमि भुवः तूष्णीमि भुवः तूष्णीमि भुवः अन्वच्यानुलोम्ये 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 शकधृशज्ञाग्लाघटरभलभ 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 क्रमशः क्रमशः अर्ह अस्त्यर्थेषु तुमुन् अस्त्यर्थेषु तुमुन् पर्याप्तिवचने एकनिमिषं पर्याप्तिवचनेषु अलमर्थेषु कर्तरिकृत् कर्तरिकृत् भव्यगेयप्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा जन्याप्लाव्यापात्या वा लः कर्मणि च भावे चाकर्मकेभ्यः लः कर्मणि च भावे चाकर्मकेभ्यः लः कर्मणि च भावे चाकर्मकेभ्यः तयोरेव कृत्यर्थकलर्ताः तयोरेव कृत्यक्तखलर्थाः आदिकर्मणि तः कर्तरि च आदिकर्मणिक्तः कर्तरि च गत्यर्था कर्मकश्लिषशींस्था गत्यर्था कर्मकश्लिषशींस्था आसवसजनरुहजीर्यर्तिभ्यश्च आसवसजनरुहजीर्यतिभ्यश्च
दाशगोघ्नौ सम्प्रदाने दाशगोघ्नौ सम्प्रदाने दाशगोघ्नौ सम्प्रदाने भीमादयोपादाने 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 ताभ्यामन्यत्र उणादयः ताभ्य ताभ्यामन्यत्रोणादयः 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 तोदिकरणे च कुतोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः द्रव्यगतिप्रत्यवसानार्थेभ्यः लस्य लस्य तिप्तझीसिप्तस्तमिप्वस्मस् तिप्तझीसिप्तस्थमिवस्मस् त आतां झ तासातां ध्वमिड्वहिमहिङ् त आतां झथासाथां ध्वमिड्वहिमहिं त आतां झथासाथां ध्वमिड्वहिमहिं टित आत्मने पदानां टेरे टित आत्मने पदानान्टेरे टित आत्मने पदानान्टेरे हासस्से थासस्से लिटस्तझयोरे शिरेच लिटस्तझयोरे शिरेच लिटस्तझयोरे शिरेच। अस्तु धन्यवादाः Did we cover 80? Yes महोदय। अस्तु chanting mark test, somebody please put up your hands. Many people are there. So I will see who all put up your hands yesterday. Just give a chance. Sham Subramanian. Sham Subramanian. श्रूयते वा मीनाक्षी? श्रूयते। अहम् इदानीं प्रथमाध्यायस्य मॉक टेस्ट कर्तुम् इच्छामि। अस्तु। तथा युक्तं चानीप्सितम् अकथितं च गतिबुद्धिप्रत्यवसानार्थशब्दकर्मकाणामनिकर्तासनौ हृक्रोरण्यतरस्यां स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च प्राग्रीश्वरान्निपाताः छादयो सत्त्वे प्रादयः उपसर्गाः क्रियायोगे गतिश्च ऊढ्यादिच्छुडाचश्च अनुकरणं चानिति परम् आदरानादरयोः सदसति भूषणेलम् अन्तःपरिग्रहे कणे मनसि श्रद्धा जीविकोपनिषदावौपम्ये ते प्राग्धातोः छन्दसि परेऽपि विविहिताश्च कर्म प्रवचनीयाः अनुर्लक्षणे तृतीयार्थे हीने उपोधिके च अपपरिवर्जने आङ्मर्यादावचने लक्षणेऽर्थं भूताख्यान भागवीप्सासु प्रतिपर्यनवः अभिरभागे तसौमत्वर्थे तसोमत्वर्थे अयस्मयादीनि छन्दसि
बहुषु बहुवचनं द्वेषयोर्द्विवचनैकवचने कारके गृहमपाये पादानं भीत्रार्थानां भयहेतुः पराजयरसोढः वारणार्थानामीप्सितः अन्तर्धौ एनादर्शनमिच्छति आख्यातोपयोगे जनिकर्तुः प्रकृतिः भुवः प्रभवः कर्मणाय आम प्रत्ययवत् क्रियोनुप्रयोगस्य प्रोपाभ्यां युजेर यज्ञपात्रेषु समहक्ष्णुवः भुजो नवने नेरणौ यत्कर्मणौ चेत् स कर्ता नाध्याने भीष्म्योर्हेतुभये कृधिवञ्चोः प्रलम्भने यः सम्माननशालिनी कर्णयोश्च मिथ्योपपदात् क्रियोऽभ्यासे स्वैतनितः कर्तभिप्राये क्रियाफले अपादतः निचश्च समुदाङ्घ्यो यमो ग्रन्थे कणे मनसि श्रद्धा प्रतिघाते पुरोव्ययम् अस्तञ्च अच्छगत्यर्थवदेषु अदोनुपदेशे हस्ते नित्यं हस्ते पाणावपयमने प्राध्वं बन्धने जीविकोपनिषदावौपम्ये ते प्राग्धातोः छन्दसि परेऽपि प्रविहिताश्च कर्म प्रवचनीयाः अनुर्लक्षणे तृतीयार्थे लघु संयोगे गुरु दीर्घञ्च यस्मात् प्रत्यय विधिस्तदादि प्रत्ययेङ्गं सुप्तिङन्तं पदं नेर्विषः परिव्यवेभ्यः क्रियः विपराभ्याञ्जेः आङ्गोदो नास्य विहरणे क्रीडोनु सम्परिभ्यश्च समवप्रविभ्यस्तः प्रकाशनस्थेयाख्ययोश्च उदोनूर्ध्वकर्मणि। इदानीम् अहं केवलं सूत्राणि पृच्छामि, केवलं सूत्राणि पूरणीयं। निष्ठा प्रथमाध्याये वाहिताज्ञा चत्वारि वा? निष्ठाशीं स्विनिमिदिक्षिदिदृशः निशस्तितिक्षायां तावदेव। नपदान्त नपदान्तद्विर्वचनवरे यलोपस्वर सवर्णानुस्वार दीर्घजश्चर विधिषु गन्धनावक्षेपण सेवन साहसिक्य प्रतियत्न प्रकथनोपयोगेषु क्रियः लियः सम्माननशालिनी करणयोश्च युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः लक्षणेत्थं भूताख्यान भागवीप्सासु प्रतिपर्यनवः अपिः पदार्थ संभावनानवसर्गगर्हा समुच्चयेषु। अतीव उत्तमरीत्या उक्तवती, सम्यक् उक्तवती। मध्ये मध्ये पदानां विषये अपि किञ्चित्। इदानीं भय इति वदामि, किं वदति? भय कर्तुः कर्तुरीप्सिततमं कर्म तथा युक्तं सानीप्सितम् अकथितं च जनिकर्तुः प्रकृतिः. That also can be there. So kartuhu. So இந்த மாதிரி क्वेश्चंसக்கு प्रिपेयर ஆகணும். भयक भय हेतुः भीत्रार्थानां भय हेतुः पराजयरसोढः. चलन नेक्स्ट चलन शब्दार्थेभ्यश्च अणावकर्मकात् निगरण चरणार्थेभ्यश्च अन्यत् गत्यर्थ कर्मणि तृतीया चतुर्थ्यौ चेष्टायामनध्वनि चतुर्थी संप्रदाने तत् सम्यक् अस्ति.
अच्छगत्यर्थवदेषु तदपि अस्ति। तर्हि भवत्या प्रश्नः करणीयः अच्छ तत्र गत्यर्थ इति आरम्भे अस्ति वा मध्ये अस्ति वा इति। निवचने च मध्ये पदे निवचने च नित्यं हस्ते पाणावपयमने। तर्हि पदानां विषये किञ्चित् अवधानं दत्वा तादृश मार्क् टेस्ट् अपि स्वीकर्तव्यम्। अस्तु, धन्यवादः, अतीव समीचीनतया कृतम्। इदानीं सर्वे सन्ति। राघवेन्द्र कश्यप, भवान् किं वक्तुम् इच्छति? So before I go to other students, see, because the time is very less, teaching and practicing is very less. So when we finish, so we have this week I will be doing Tritiya Adhyaya Chaturtha Pada 41 to 80. So next week I will be doing 81 to 117. So Chaturtha Pada is over. After next week we will do mock test practice. At least for 2 weeks we will do mock test practice, that is 6 to 10 and 13 to 17. Or 1 week we will see, 1 week we will see and see. So what, so 1 minute. So 30, now we are in 28, which means this week I will continue. 7th we will finish Tritiya Adhyaya. After we finish Tritiya Adhyaya, we can go for the mock test and the reading test. Whoever wants to do whatever, you can go. So 10, 11, 12, 13, 14, we'll have 5 days for all the reading and mock test. But I will be doing the mock test from today only, but still we will have 5 days exclusively for 5 classes exclusively for mock test and revision test. So new lesson will not be taught on those days from 10 to 14. Just thinking like this, loud thinking. Then from the 17th onwards, I will schedule the test. So again, I have to decide how to schedule this test, whether this has to be in this slot only, because there are so many people, say around 50, 60 people are there. For each person, like just now I conducted the mock test for Meenakshi. It took me 10 minutes to ask her the right questions and to decide whether she has studied everything. So it takes 10 minutes to assess, minimum 10 minutes to assess a candidate, whether he or she has studied very well, how much they know whether they have done the pronunciation well, etc. It takes 10 minutes to know. At least 5 minutes it is definitely required. So it depends on the external judge. He or she may even assess for 1 or 2 5 minutes maximum. I think definitely 5 minutes will be there for everybody. So with that in mind, if we do in the class, we will be 5 to 5:30, we will be able to cover only 3 people. So three like that, if we keep on covering, we'll be covering. So we should do some bigger slots. So I will open some slots in a Google Drive. I will think about the slots. I will open the slots in a Google Drive and conduct this exam from 17th to 21st. I will have all the slots open. For some people who want weekend slots, I will see if it is possible. Again, the external judge also should be available. So it is not about me putting the slots. So it is about the external judge being available. So, or we have to do this test in 2 parts. That is, first memorizers, for which external judge will be there. Then one more external judge, I will call another external judge for the reading Parayanam kind of a thing. So I have to think about this this procedure, and it is going to take time. No, I will think about this. It is going to take time, means the conducting the exam is going to take time. That's what I'm saying. And I am thinking of not disturbing the class for the sake of exam.
because the class should go on, and then that this one should go on. Let me see whether my time, the external judge time, and everything should match. So let me think about this and come back to you all. Say maybe by Friday I will decide everything, and I will announce, so that by latest by Friday or by next Monday, I will announce everything, so that you are all clear as to what you need to do for the test. This is regarding Ashtadhyayi. येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. I am seeing many hands being raised, so I understand you all want to recite. I don't know how to manage this. We are having half an hour, and so we have to finish the teaching, and then we have to go for the mock test. We should not have teaching when we are having mock test. Okay, dhanyavadaha.